नमस्कारः मित्राणि, अद्य गुरुपूर्णिमा पर्वमस्ति। मम जीवनस्य सर्वान् गुरून् अत्र अहं स्मरामि। गु इत्युक्ते अन्धकारः, रु इत्युक्ते प्रकाशः। गुरुः अज्ञानस्य अन्धकारं दूरीकृत्वा ज्ञानस्य दीपम् अस्माकं मनसि प्रज्वलति। आषाढमासस्य पौर्णिमायां महाभारतस्य कर्तृ महर्षिवेदव्यासस्य जन्मदिनमस्ति। अतः अस्मिन् दिने व्यासपूर्णिमा इत्यपि आचरन्ति। गुरुं विना मुक्तिः न लभ्यते। अतः एव दासश्रेष्ठः पुरन्दरदासेन कन्नडभाषायां गुरुविन गुलामनागुव तनक दोरेयदण्ण मुकुति इति उक्तमस्ति। गुरुरेव गतिः गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे, न गुरुः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो इति प्रसिद्ध गुरुश्लोकमस्ति। अस्मिन् श्लोके उकारान्तः पुल्लिङ्गः गुरुशब्दस्य प्रथमाविभक्तितः सम्बोधनाविभक्तिपर्यन्तं सर्वाणि रूपाणि सन्ति। गुरुरेव गतिः, गुरुः प्रथमाविभक्ति एकवचनं। गुरुमेव भजे, गुरुं द्वितीयाविभक्ति एकवचनं। गुरुणैव सहास्मि, गुरुणा तृतीयाविभक्ति एकवचनं। नमो गुरवे, गुरवे चतुर्थी विभक्ति एकवचनं। न गुरोः, गुरोः पञ्चमी विभक्ति एकवचनं। शिशुरस्मि गुरोः षष्ठी एकवचनं। मतिरस्ति गुरौ, गुरौ सप्तमी विभक्ति एकवचनं। मम पाहि गुरो, गुरो सम्बोधना विभक्ति एकवचनं। पुनः नूतनविषयं स्वीकृत्य आगमिष्यामि। तावत्पर्यन्तं नमस्कारः, पुनर्मिलामः। जयतु संस्कृतं, जयतु भारतम्।